रुखको रुख है, अर्पण गरे जल। यसरी यसरी लिएर यसरी जल दिनु है। ओम भवदेवं तर्पयामि, ओम सर्वदेवं ईशान देवं तर्पयामि, ओम पशुपतिं देवं तर्पयामि, ओम उग्रं देवं तर्पयामि, ओम रुद्रं देवं तर्पयामि, ओम भीमं देवं तर्पयामि, ओम महन्तं देवं तर्पयामि, ओम भवस्य देवस्य पत्नीं तर्पयामि, ओम सर्वस्य देवस्य पत्नीं तर्पयामि, ओम ईशानस्य देवस्य पत्नीं तर्पयामि, ओम पशुपतिर्देवस्य पत्नीं तर्पयामि, ओम उग्रस्य देवस्य पत्नीं तर्पयामि, ओम रुद्रस्य देवस्य पत्नीं तर्पयामि, ओम भीमस्य देवस्य पत्नीं तर्पयामि, ओम महतो देवस्य पत्नीं तर्पयामि।